जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। यद्यपि अर्थक्रियाकारिता व्यक्तौ एव भवति, प्रवृत्तेः निवृत्तेश्च योग्या व्यक्तिः एव भवति, तथापि आनन्त्याद् व्यभिचारदोषाच्च व्यक्तौ शब्दस्य संकेतः कर्तुं न शक्यते। व्यक्तौ संकेतग्रहे व्यक्त्यन्तरे संकेतग्रहस्य असंभवात् तस्या अपि व्यक्तेः तेन पदेन उपस्थितेश्च संकेतग्रह पदार्थोपस्थित्योः कल्पितः यः कार्यकारणभावः वर्तते तत्र व्यतिरेक व्यभिचार नामा दोषः समापतति। एतेन कार्यकारणभावः विघटितः भवति। संकेतग्रह काले सर्वाः व्यक्तयः उपस्थिताः न भवन्ति, अतः सर्वासु व्यक्तिषु संकेतग्रहः कर्तुं न शक्यते। यदि गोत्वरूप सामान्य संबंधेन सर्वासां गोव्यक्तीनां प्रत्यक्ष विषयता कल्प्यते, तदापि व्यक्तीनाम् आनन्त्येन एकस्मिन्नेव शब्दे अनन्तानाम् अभिधाव्यापाराणां कल्पनायाः आपत्तिः भवति। अतः व्यक्तौ संकेतः कर्तुं न शक्यते। एवं व्यक्तौ संकेतग्रहे आनन्त्यं व्यभिचारश्च पुनः व्यक्तौ संकेतग्रहे अन्यः अपि दोषः समापतति। तत्र प्रयोगः भवति गौ शुक्लः चलोडित्थः इति। एका एव गोव्यक्तिः वर्तते, तस्यामेव शुक्लशब्दस्य गोशब्दस्य चलशब्दस्य डित्थशब्दस्य च प्रयोगः भवति। यदि व्यक्तौ संकेतग्रहः स्वीक्रियते तर्हि गोशब्दः यां गोव्यक्तिं बोधयति तामेव शुक्लादयः शब्दाः अपि बोधयन्ति। व्यक्तेः अत्र एकत्वेन व्यक्तिरूपस्य अर्थस्य एकत्वेन गोशुक्लचलडित्थशब्दानां पर्यायत्वापत्तिः स्यात्। पर्यायशब्दानां निष्प्रयोजनं प्रयोगः कुत्रापि न भवति। यथा आकाशः, नभः, गगनम् इति। एवमेव व्यक्तिः एव यदि संकेतिता स्यात् तर्हि गौ शुक्लश्चलोडित्थः इत्यादीनां शब्दानां विषय विभागः न प्राप्नोति। अत्र गो शब्दस्यापि विषयः स एव व्यक्तिः, शुक्ल शब्दस्यापि विषयः स एव व्यक्तिः,
चल शब्दस्यापि सैव व्यक्तिः एवं डित्थ शब्दस्यापि सैव व्यक्तिः एका एव व्यक्तिः एतेषां चतुर्णां शब्दानां विषयः भवति। अतः एतेषां शब्दानां विषयः यः विभक्तः वर्तते स विषय विभागः, अर्थः यः विभक्तः वर्तते सोऽर्थ विभागः न प्राप्नोति। भाष्यकृता हि येषां शब्दानां विषयः विभक्तः गो शब्दः गोत्वे, शुक्ल शब्दः शुक्लगुणे, चल शब्दः चलनक्रियायां, डित्थ शब्दश्च डित्थ इति स्फुटात्मक संज्ञायां प्रयुज्यते। अतः एतेषां शब्दानां प्रवृत्ति निमित्तानि चत्वारि भवन्ति। गो शब्दस्य प्रवृत्ति निमित्तं जातिः गोत्वरूपा जातिः, शुक्ल शब्दस्य शुक्लरूपः गुणः, चल शब्दस्य चलनक्रिया, डित्थ शब्दस्य डित्थ इति स्फुटात्मक संज्ञा च इति व्यक्तेः उपाधिषु यदा संकेतग्रहः क्रियते तदा येषां शब्दानां विषयस्य विभागः भवति। कि केचन शब्दाः जातिविषयाः, केचन गुणविषयाः, केचन क्रियाविषयाः, केचन संज्ञाविषयाश्च भवन्ति इति। तदेव उक्तं गौ शुक्लश्चलो डित्थः इत्यादीनां विषय विभागः न प्राप्नोति इति। इति पदस्य अर्थः हेतुः। अतः तस्मात् कारणात् तदुपाधौ एव संकेतः तस्याः व्यक्तेः उपाधौ एव जात्यादि रूपे उपाधौ धर्मे एव संकेतः स्वीक्रियते, न तु धर्मिणी व्यक्तौ, धर्मिण्यां व्यक्तौ संकेतग्रहः न स्वीक्रियते। अत्र जात्यादयः शब्दाः, जात्यादयः अर्थाः उपाधि शब्देन उक्ताः। तत्र उपाधि नाम कथम इति विषये उक्तं वर्तते यत् यथा जले उष्णधर्मः यदा आगच्छति तदा तत्र भवति उपाधि वह्निः। वह्नि संयोगेन तत्र उष्णत्वरूपः धर्मः जले समागच्छति। समीपस्थे स्वसंबद्धे पदार्थे यः स्वनिष्ठं धर्मम् आसमन्तात् दधाति स्थापयति स एव उपाधि उच्यते। अग्निः उपाधि वर्तते यतो हि स्वसमीपस्थे स्वसंबद्धे जले स्वनिष्ठम उष्णत्वरूपं धर्मं जले आदधाति, येन जलम उष्णम इति व्यवह्रियते। अतएव जलनिष्ठः उष्णगुणः औपाधिकः उच्यते, यतः उपाधेः वह्नेः स आगतः वर्तते। एवं अत्र जात्यादयः ये धर्माः सन्ति ते अभिधेयाः यत्र मन्यन्ते। अतः अभिधेयत्वम् एवं च वाच्यत्वं
जात्यादि धर्मेषु भवति। यतो हि अभिधा बुद्ध्यत्वम् अभिधा विषयत्वं वाच्यत्वम् इति स्वीक्रियते। जात्यादौ यद वाच्यत्वं वर्तते तद वाच्यत्वं जात्यादि संबद्धायां व्यक्तौ अपि आगच्छति। जात्यादि धर्मनिष्ठं वाच्यत्वं व्यक्तौ अपि आगच्छति। जात्यादयः उपाधयः सन्ति, अतः स्वसंबद्धायां व्यक्तौ स्वनिष्ठं वाच्यत्वधर्मं व्यक्तौ अपि संक्रामयन्ति। अतः व्यक्तौ अपि वाच्यत्वस्य व्यवहारः भवति। व्यक्तिः अपि वाच्या। एवं तद् व्यक्तिविषयकः यः अन्वयः भवति, प्राथमिकः यः शाब्दबोधः भवति, तस्य विषये अन्वये अथवा अन्विते पदार्थेपि वाच्यत् व्यवहारः भवति। अतएव वाक्यार्थभूतानां संबद्धभूतानां वा अलङ्काराणां वाच्यत्वं ध्वनिकारादिभिः व्याहृतं वर्तते। तत्र वाच्यः प्रसिद्धो यः प्रकारैरुपमादिभिः बहुधा व्याकृतः शून्यैः काव्यलक्ष्मविधायिभिः इत्यादि। अतएव एते उपाधिपदेन उच्यन्ते, यतो हि एते जात्यादयः धर्माः स्वनिष्ठं वाच्यत्वं व्यक्तौ अपि आदधति। एवं विधः अभिप्रायः काव्यप्रकाशस्य विवरणटीकायां प्रदर्शितः वर्तते। अस्तु, इत्थम् आनन्त्यात् व्यभिचारात् गवादिपदानां विषयस्य विभागस्य अप्राप्तेश्च व्यक्तौ संकेतग्रहः स्वीकर्तुं न शक्यते। संकेतविषयता व्यक्तौ न भवति, अपितु तस्याः व्यक्तेः उपाधौ एव संकेतग्रहः तत्तदुपाधौ एव संकेतः इति अभिहितम्। पुनः अग्रिमः ग्रन्थः वर्तते यत्र उपाधिः विभज्यते। उपाधिश्च द्विविधः। उपाधिः यः वर्तते व्यक्तेः स द्विविधः भवति। वस्तुधर्मः वक्तृयदृच्छा सन्निवेशितश्च। यः धर्मः वस्तुनः पदार्थस्य वास्तवः धर्मः भवति, न तु कल्पितः धर्मः, स वस्तुधर्मः उच्यते। यथा जातिः गुणः क्रिया च एते वस्तुधर्माः उच्यन्ते। गविविद्यमानाः जाति गुणक्रियारूपाः ये धर्माः सन्ति, ते कल्पिताः न सन्ति। ते धर्माः तत्र स्वयं भवन्ति। तत्र गोत्वरूपः यः धर्मः भवति गवी, स धर्मस्तु तत्र जन्मना एव भवति। तत्र गोत्वं या जातिः उच्यते।
स धर्मः गोपदार्थे जन्मतः एव भवति। गुणः यः वर्तते स तु पश्चात् एति उत्पत्तेः अनन्तरं तत्र शुक्लः गुणः आगच्छति। एवं क्रिया या वर्तते चलनक्रिया सा पश्चादेति सा चलनक्रिया रूपः धर्मः सर्वदा तत्र गवी न भवति, किंतु गोत्वरूपः धर्मः शुक्लगुणरूपः धर्मश्च तत्र सर्वदा भवति। गुणोपि प्रायेण तत्र तिष्ठति, कदाचित् तत्र गुणस्यापि अपसर्पणं भवतु नाम इति त्वन्यत्। शुक्लगुणस्यापि अपसर्पणं भवति क्वचित् इति तु अन्यत् वर्तते। तो एते वस्तुधर्माः सन्ति, जाति गुण क्रिया रूपाः धर्माः ते वस्तूनि एव तिष्ठन्ति। पुनश्च अपरः उपाधि वर्तते वक्त्री यदृच्छा सन्निवेशितः। वक्तुः या वर्तते स्वेच्छा, यदृच्छा शब्दः निपातितः अस्ति तस्य अर्थः वर्तते स्वेच्छा। तो वक्तुः यदृच्छया स्वेच्छया तत्र गवादिपिण्डे कल्पितः एकः धर्मः भवति, सन्निवेशितः धर्मः भवति। यह धर्मः संज्ञारूपः उच्यते। यथा कश्चित् काचित् वा गौः वर्तते, तस्य नाम दित्थ इति क्रियते। तर्हि संज्ञाकरणं वक्तुः इच्छायाः अधीनं वर्तते। कस्यचित् पुत्रः जायते, तस्य स्वेच्छया नाम क्रियते दशम्यां पुत्रस्य इत्यादि वचनात्। देवदत्त इति एवं रामादयः अपि संज्ञाः क्रियन्ते। एष संज्ञारूपः धर्मः तत्र व्यक्तौ वस्तुतः न भवति, अपितु संकेतसम्बन्धेन स तत्र कल्पितः भवति। अतः उक्तं वक्त्री यदृच्छा सन्निवेशितश्च। एवं उपाधिः यः वर्तते स उपाधिः द्विविधः भवति। वस्तुधर्मः वक्त्री यदृच्छा सन्निवेशितश्च। पुनः वस्तुधर्मः यः वर्तते, वस्तुधर्मः यः जाति गुण क्रियारूपः अस्ति, स वस्तुधर्मोऽपि द्विविधः उक्तः। एकः सिद्धः वर्तते, एकः साध्यः वर्तते। तत्र सिद्धः धर्मः गुणरूपः जातिरूपः गुणरूपश्च स्वीक्रियते। सिद्धः धर्मोऽपि द्विविधः, सिद्धः साध्यश्च। साध्यरूपः धर्मः क्रिया उच्यते। सा क्रिया साध्यत्वेन प्रतीयते। यस्मिन् धर्मे कारकान्वयस्य आकांक्षायाः जनकत्वं भवति, स क्रियारूपः धर्मः साध्यः उच्यते। क्रियायां साध्यत्वं नाम
कारकान्वय जनक ज्ञान विषयत्वम् एव वर्तते। क्रिया पदार्थे ज्ञाते सति अस्याः क्रियायाः साधकं कारकं किं वर्तते इति आकांक्षा जायते। अतः यस्मिन् धर्मे क्रिया कारकाकांक्षा जनकत्वं भवति स एव धर्मः अत्र साध्य शब्देन उक्तः। सर्वाः क्रियाः धातुना साध्यत्वेनैव अभिधीयन्ते। सा क्रिया निष्पन्ना भवेत्, अतीता भवेत् अथवा अनतीता भवेत्, भाविकालिनी भवेत्। अतएव उक्तं वर्तते यावत् सिद्धमसिद्धं वा साध्यत्वेनैव उच्यते आश्रितक्रमरूपत्वात् क्रिया सा अभिधीयते। तो साध्य धर्मः अस्ति क्रिया। अग्रे ग्रन्थः सरति तत्र सिद्धः यः वर्तते धर्मः स्वः सिद्धोऽपि धर्मः द्विविधः वर्तते। एकः पदार्थस्य प्राणप्रदः, द्वितीयः विशेषाधानहेतुश्च। तत्र पदार्थस्य प्राणप्रदः धर्मः वर्तते जातिः। तत्र उच्यते तत्र आद्यो जातिः। आद्यः यस्मिन् धर्मे पदार्थ प्राणप्रदत्वं भवति स धर्मः जातिः उच्यते। गो व्यक्ति रूपः पदार्थः गोपदेन तदैव व्यवहर्तुं शक्यते यदा तत्र विद्यमानं गोत्वं ज्ञायते। धर्मी स्वरूपमात्रस्य ज्ञानेन कश्चन अपि पदार्थः गोपदेन व्यवहरणीयः न भवति। अन्यथा यत्र गोत्वं न ज्ञातं स घटोपि धर्मीस्वरूपमात्रेण गोपदेन व्यवहार्यः स्यात्। जातिः स धर्मः येन पदार्थे व्यवहार योग्यता संपाद्यते। पदार्थस्य प्राणप्रदः, अत्र प्राण शब्देन व्यवहार योग्यता ग्राह्या। पदार्थाय धर्मी रूप पदार्थाय प्राणम व्यवहार योग्यतां यः प्रददाति स धर्मः पदार्थ प्राणप्रदः जातिः भवति। अतएव उक्तं तत्राद्यः धर्मः वर्तते जातिः। अपरः धर्मः भवति विशेषस्य आधानस्य हेतुः। सजातीयेषु पदार्थेषु भेदस्य हेतुः यः भवति धर्मः स विशेषाधान हेतुः उच्यते। यथा गोत्वेन सर्वाः गोव्यक्तयः
समानाः सन्ति तत्र गोत्वेन समानासु सजातीयासु गोव्यक्तिषु भेदः शुक्लादि धर्मेण क्रियते। अयं शुक्लः गौः अयं कृष्णः गौः इति। अतः सजातीयेषु पदार्थेषु विशेषस्य आधानं यस्मात् भवति स धर्मः विशेषाधान हेतुः वर्तते। अयमेव धर्मः गुणः उच्यते। ग्रंथे वर्तते तत्र आद्यो धर्मः जातिः वर्तते। स जातिरूपः धर्मः कथं पदार्थस्य प्राणप्रदः पदार्थे तत्तत्पदेन व्यवहारयोग्यतायाः नियामकः भवति इति उक्तम्। तत्र उक्तं हि वाक्यपदीये इति वर्तते। न हि गौः स्वरूपेण गौः नाप्यगौः गोत्वाभिसंबन्धात् तु गौः इति। अस्य अर्थः वर्तते गौः इति प्रथमपदस्य अर्थः वर्तते गोपदार्थः। गोरूपा व्यक्तिः पदार्थभूता गो व्यक्तिः स्वरूपेण ज्ञातेन केवलेन धर्मी स्वरूपेण। गौः गौरिति शब्देन व्यवहारयोग्यः न भवति। एवं न अपि अगौः अगौः अयं वर्तते गो भिन्नः अयं वर्तते इति व्यवहारस्यापि विषयः न भवति। दूरात् यदि कश्चन धर्मीरूपः पदार्थः प्रतीयते तत्र धर्मी स्वरूपमात्रं ज्ञातं कि किंचित् अस्ति। जातेः व्यंजकम् अवयवसंस्थानम् अवयवसंयोगविशेषः न ज्ञातः वर्तते। अतः तत्र गोत्ररूपा जातिः न ज्ञाता, केवलं धर्मी स्वरूपं ज्ञातम्। तद्धर्मी स्वरूपमात्रस्य ज्ञानस्य दशायां स पदार्थः गोरूपः गोरूपः पदार्थः गौः अस्ति इत्यपि वक्तुं न शक्यते। एवं अगौः वर्तते गो भिन्नः वर्तते इत्यपि वक्तुं न शक्यते। तो गौः अगौः इति यौ शब्दौ तयोः अन्यतरेण एकेनापि शब्देन सव्यवहार विषयः न भवति। तु परन्तु गोत्वाभिसंबन्धात् गोत्वस्य संबन्धः यदि तत्र ज्ञायते अवयवसंस्थानं स्फुटं भवति तेन तत्र गोत्वस्य ग्रहः भवति। गोत्ववत्तया यदा ज्ञानं भवति तदा गौः अर्थात गौरयं वर्तते इति गो शब्देन व्यवहार योग्यता तत्र सिद्ध्यति। स्वरूपमात्रेण गोरूपः पदार्थः न गो शब्देन व्यवहर्तुं शक्यः नापि अगौ गो भिन्नः इति पदेन व्यवहर्तुं शक्यः। अपितु गोत्ववत्तायाः यदा ज्ञानं भवति गोत्वसम्बन्धस्य तत्र ज्ञानं भवति तदैव गौः इति पदेन व्यवहर्तुं शक्यते। एवं अस्यां पंक्तौ गौः शब्दस्य प्रयोगः
चतुर्धा वर्तते। तत्र प्रथमः गौः इति पदम् अर्थपरं वर्तते, गो व्यक्तिवाचकम्। द्वितीयः गौः इति पदं यदस्ति तत् शब्दपरं वर्तते, गौरिति शब्देन इत्यर्थः। एवं अगौः इति पदस्य घटकं गौः इति पदं वर्तते, सोऽपि स्वरूपपरम् एव वर्तते। गोत्वाभिसंबन्धात् तु गौः, तो गौः इति शब्देन व्यवह्रियते। एवं अत्र प्रथमः यः गौः इति शब्दः वर्तते स वर्तते अर्थपरकः। एवं च त्रयः प्रयोगाः ये सन्ति गौः इति शब्दस्य, ते सर्वे शब्दपरकाः सन्ति, स्वरूपबोधकाः सन्ति। एतद् वचनेन इदं सिद्धं यत् येन धर्मेण कस्यचित् पदार्थस्य व्यवहारयोग्यता सम्पाद्यते, स धर्मः जातिः अस्ति। व्यवहाररूपप्राणस्य साधकत्वेन स धर्मः पदार्थप्राणप्रदः उच्यते। अत्र एवं जातेः लक्षणं जातं प्रदत्वं जाति, पदार्थप्राणप्रदः धर्मः जातिः। यस्मिन् धर्मे पदार्थ व्यवहार योग्यता जनकत्वं भवति, स एव धर्मः जातिः उच्यते। नित्यम् एकम् अनेकानुगतं सामान्यम् अनुवृत्ति प्रत्यय हेतु सामान्यम् इत्यादि यल्लक्षणं काणादादि दर्शनेषु लभ्यते, तदेव इह आश्रयितुं न शक्यते। यतोहि यथा जाति शब्दः वर्तते, तत्र जाति शब्दस्य संकेतितः धर्मः वर्तते जातित्वनामकः धर्मः। यह जातित्वनामकः धर्मः अस्ति स गोत्वघटत्वास्पत्वादिषु जातिषु वर्तते। अयं जातित्वरूपः धर्मः यः भवति सो खण्डः वर्तते। तत्र जातित्वं पारिभाषिक जातित्वं तत्र न भवति, अर्थात जातित्व धर्मः यः वर्तते स जातिः नास्ति। अतः अत्र काव्य प्रकाशे जाति शब्देन अखण्डः धर्मः ग्राह्यः। एवं जातित्वम् अखण्डः धर्मः वर्तते, अतः जाति शब्दस्यापि तत्र जातिवाचकत्वम् अर्थात जातित्व संकेतवत्वं सिद्ध्यति। अतएव जातिः अखण्डो धर्मः न तो नित्यानेक समवेत मात्रम् जात्यादि पदस्येव चतुर्बहिर्भावापत्तेः। अतः जातिपदस्य संकेतितः यः धर्मः जातित्वरूपः वर्तते, सोऽपि अस्मिन् मते जाति शब्देन उच्यते। जाति शब्दस्य जातिरेव वाच्या इति वक्तुं न शक्यते। यथा व्यक्तिशक्तौ आनन्त्यादि दोषः आगच्छति, तथैव जातिपदस्य जातित्वे शक्ति स्वीकारे तत्र आनन्त्यादि दोषः स्यात्।
अतः जातित्वम् अत्र अखण्डः धर्मः ग्राह्यः येन धर्मेण पदार्थे व्यवहार योग्यता साध्यते। अग्रे ग्रन्थः वर्तते द्वितीयो गुणः। द्वितीयः यः सिद्धः गुणः वर्तते यः विशेषाधान हेतुः अभिहितः स धर्मः गुणः उच्यते। अनेन किं क्रियते तर्हि उच्यते शुक्लादिना हि लब्धसत्ताकं वस्तु विशिष्यते। गोत्वरूपया जात्या लब्धा सत्ता व्यवहार योग्यता येन तद वस्तु गोपदार्थ रूपं वस्तु शुक्लादि गुणेन विशिष्यते पृथक्तया ज्ञाप्यते। गोत्वेन धर्मी रूपाः सर्वे पदार्थाः गोपदेन व्यवहार्याः सिद्धाः किन्तु तत्र विशेषः भवति शुक्लादिना एव। अतः शुक्लादिरूपः यः वर्तते धर्मः स विशेषाधान हेतुः गुणः उच्यते। जातेः कार्यं वर्तते व्यक्तौ व्यवहार योग्यताया संपादनम् एवं जात्या व्यवहार योग्यासु व्यक्तिषु भेदस्य कारणं यः धर्मः शुक्लादिरूपः धर्मः स धर्मः उच्यते। विशेषाधान हेतु स एव गुणः उच्यते। इत्थम् अत्र वस्तु धर्मः यः सिद्धः वर्तते तद विषये प्रतिपादितम्। पुनश्च यः साध्य रूपः धर्मः स कः वर्तते तर्हि तद विषये उच्यते साध्यः पूर्वापरिभूतावयवः क्रियारूपः। साध्य धर्मः वर्तते क्रियारूपः। यस्मिन् धर्मे आकांक्षाजनक ज्ञान विषयता भवति। अर्थात यस्य ज्ञानेन कारकान्वयस्य आकांक्षा भवति। तो कारकान्वय जनक ज्ञान विषयत्व रूपम साध्यत्वम अत्र वर्तते। अथवा क्रिया पदार्थस्य ज्ञाने सति कारक पदार्थ ज्ञानस्य इच्छा आकांक्षा श्रोतरी जन्यते। यदि श्रोत्रा श्रूयते पचति तर्हि तत्र आकांक्षा भवति कः पचति किं पचति केन कारणेन पचति कस्मै पचति इत्यादि। किंतु क्रियांतरस्य आकांक्षा न भवति। पचति इति पदश्रवणेन या पाकक्रिया बोध्यते तस्याः ज्ञानेन क्रियांतर तदन्वयी क्रियांतर ज्ञानस्य आकांक्षा न भवति। अतः क्रियांतरान्वय
ज्ञानस्य अजनकत्वम् अनुत्थापकत्वं क्रियारूपे पदार्थे अस्ति। अतः क्रियांतराकांक्षानुत्थापकत्वम् अथवा क्रियांतराकांक्षा अजनकत्वम् अपि साध्यत्वं वक्तुं शक्यते। तो क्रियारूपः एष धर्मः कीदृशः भवति तर्हि उच्यते पूर्वापरीभूतावयवः। पूर्वापरीभूताः सन्ति अवयवाः यस्य। क्रियारूपः यः धर्मः तस्य अनेके अवयवाः भवन्ति। यथा पाकक्रिया भवति, अत्र अनेके व्यापाररूपाः अवयवाः भवन्ति। यथा चुल्याम् अधिश्रयणम् आरभ्य अवश्रयणं यावत् विक्लिप्तिजनकाः यावन्तः व्यापाराः क्रियन्ते ते सर्वे व्यापाराः पाकक्रिया शब्देन ते अभिधीयन्ते। अत्र अधिश्रयण, ईंधन चालन, फुत्कार प्रभृतीनाम् अवयवानां कश्चन क्रमः भवति। युगपदेव एते अवयवाः न उत्पद्यन्ते। एते अधिश्रयणादयः अवयवाः उत्पद्यन्ते विनश्यन्ति च। वस्तुतः पूर्वापरीभावः अयं पूर्वः वर्तते अयं परः वर्तते इति व्यवहारः तत्रैव भवति यत्र अनेके पदार्थाः तत्र विद्यमानाः भवन्ति, स्थिताः तत्र भवन्ति। यथा तत्र भूतले यदि त्रयः घटाः स्थिताः सन्ति तर्हि तत्र वक्तुं शक्यते अयं पूर्वः, अयं मध्यमः, अयम् अपरः इत्यादि व्यवहारः भवति। एते तु अधिश्रयणादयः व्यापाराः क्षणिकाः भवन्ति, ते स्थिराः न भवन्ति। अतः पूर्वापरत्वस्य व्यवहारः यत्र बुद्ध्या एव कल्पयितुं शक्यते न तु वास्तवः। अतः पूर्वापरीभूतावयवः इत्यत्र पूर्वापरशब्दात् च्वी प्रत्ययः प्रयुक्तः वर्तते। अतः आरोपितं बुद्ध्या कल्पितं वर्तते पौर्वापर्यं पूर्वापरीभावः। येषु एतादृशाः अधिश्रयणादयः अवयवाः ये सन्ति, ये विक्लित्यादि रूपफलस्य जनकाः सन्ति, येषु सर्वेषु विक्लित्तिजनकत्वरूपः धर्मः भवति। विक्लित्तिजनकत्वेन ये अनुगताः भवन्ति ते सर्वे विक्लित्तिजनकत्वरूप धर्मस्य एकत्वेन सर्वे ते व्यापाराः बुद्ध्या संकलय्य पाक शब्देन अभिधीयन्ते। एवं आश्रित क्रम रूपत्वात् क्रियेति अभिधीयते इति उक्तम्। कि क्रमः तत्र भवति, स क्रमः वस्तुतः आरोपितः वर्तते। अतः बुद्ध्या प्रकल्पिता भेदः क्रियेति अपि कथितम् अस्ति। एवं यस्य धर्मस्य अवयवेषु पौर्वापर्यं कल्पितं भवति स धर्मः क्रिया उच्यते। यथा पाकः, गमनम्
इत्यादि। ईदृशेषु धर्मेषु कारकान्वय कारकान्वयस्य आकांक्षा भवति, क्रियान्वयस्य आकांक्षा जनकता येषु न भवति। इत्थं साध्य पूर्वापरि भूतावयवः क्रियारूपः इति उक्तम्। इत्थं वस्तुनः ये त्रयः धर्माः जातिः, गुणः, क्रिया, यदृच्छा चेति ये त्रयः धर्माः यत्र सन्ति तेषां विषये निरूपितम्। अग्रे तत्र वक्त्री यदृच्छा सन्निवेशित संज्ञारूपः यः धर्मः वर्तते स धर्मः कः वर्तते, कीदृशः इति प्रतिपाद्यते। तत्सम्बद्धः ग्रन्थः वर्तते डित्थादि शब्दानाम् अन्त्यबुद्धिनिर्ग्राह्यं संहृतक्रमं स्वरूपं वक्त्रा यदृच्छया डित्थादिषु अर्थेषु उपाधित्वेन सन्निवेश्यते इति सोऽयं संज्ञारूपः यदृच्छात्मक इति। अयं वक्तृयदृच्छा न सन्निवेशितः यः धर्मः स संज्ञारूपः वर्तते, सः अयं संज्ञारूपः। अयं यदृच्छात्मकः, यदृच्छा वर्तते आत्मा यस्य, अर्थात यदृच्छया एव सन्निवेशितः भवति, अतः संज्ञायाः आत्मा मुख्यं कारणं वक्तुः यदृच्छा भवति, स्वेच्छा भवति। तो यदृच्छा वर्तते आत्मा यस्य स यदृच्छात्मकः, यदृच्छा प्रेरितः, यदृच्छाजन्यः तत्र संज्ञारूपः धर्मः भवति। स संज्ञारूपः धर्मः कीदृशः अस्ति तर्हि उच्यते वक्त्रा यदृच्छया स्वेच्छया डित्थादिषु अर्थेषु, अर्थात डित्थादिषु व्यक्तिषु उपाधित्वेन, उपाधिरूपेण धर्मरूपेण सन्निवेश्यते, धर्मरूपेण तत्र सन्निवेशितः भवति। यथा गो व्यक्तिः वर्तते, तत्र डित्थ शब्दः संज्ञारूपेण सन्निवेशितः भवति, कल्पितः भवति। तर्हि संज्ञायाः स्वरूपं किं वर्तते, संज्ञा किं स्वरूपा अस्ति तर्हि उच्यते यत् डित्थादि शब्दानां स्वरूपं यदस्ति। अत्र वैयाकरणमतम् आश्रित्य मम्मटेन प्रतिपाद्यते यत् शब्दः एकः ध्वनिरूपः भवति, यः काणाद मते अनित्यः वर्तते, किंतु ये भी ध्वनिरूपैः अनित्यैः श्रूयमानैः शब्दैः कश्चन एकः नित्यः शब्दः, बौद्धः शब्दः व्यज्यते, स स्फोटः उच्यते। अतः स शब्दः यः वर्तते, स्फोटस्वरूपः यः वर्तते शब्दः, स एव संज्ञारूपेण कल्पितः भवति। स स्फोटरूपः शब्दः कीदृशः भवति
तर्हि संहृतक्रमम् उक्तम् दित्थादि शब्दानां यत् स्वरूपभूतं वास्तवं स्फोट रूपं वर्तते तत्र स्फोटात्मके शब्दे क्रमः न भाषते। यथा श्रूयमाणे दित्थादि पदे डकारादि वर्णानां पौर्वापर्य रूपः क्रमः प्रतिभाषते, किंतु स्फोट रूपे दित्थ शब्दे डकारेकारादि वर्णानां क्रमः संहृतः भवति, अक्रमः च भवति, स्फोटः नित्यः च भवति, यत्र वर्णक्रमः न भासते। अतएव उक्तं संहृतक्रमम्। एतादृशः यः स्फोटरूपः शब्दः दित्थस्फोटरूपः शब्दः यः वर्तते स कथं गृह्यते? तर्हि उक्तम् अन्त्यबुद्धिनिर्ग्राह्यम्। अन्ते भवा अन्त्या या वर्तते बुद्धिः अनुभवः तेन निःशेषेण ग्राह्यम्। स्फोटस्य स्वरूपम् अन्त्यया बुद्ध्या निःशेषेण ग्राह्यं भवति। यदि कश्चित् ड इति उच्चारयति तदा ड इति कथनेन श्रोतुः बुद्धौ कश्चन निश्चितस्य स्फोटस्य अभिव्यक्तिः न भवति। ड इत्यनेन डमरुः अपि भवितुम् अर्हति, डकारः अपि भवितुम् अर्हति, किन्तु यदा ड इति श्रूयते तदा तत्र निश्चयः भवति यत् डमरुतु इति शब्दः न भविष्यति। तर्हि डी इति उक्तं तो किं डिंडीर फेनवाचकः डिंडीर शब्दः भवति अथवा डित्थ शब्दः भवति। एवं पूर्व वर्णानां श्रवणेन अनुभवेन कश्चन संस्कारः आत्मनि जायते। तो पूर्व वर्णानाम् अनुभवेन जन्याः ये संस्काराः सन्ति तैः संस्कारैः सह अन्तिमस्य दित्थ इत्यत्र थकारोत्तरवर्तिनः अकारस्य यदा श्रवणं भवति तदा दित्थ इति स्फोटात्मकस्य शब्दस्य स्वरूपं निर्ग्राह्यं भवति, निःशेषेण संपूर्ण रूपेण ग्राह्यं भवति। तत्र श्रूयमानैः ध्वनिभिः ध्वन्यात्मकैः शब्दैः स्फोटस्य व्यंजकत्वं व्याकरणशास्त्रे उक्तं वर्तते। ध्वन्यालोकादौ अपि तत्र प्रतिपादितं वर्तते, लोचनादौ अपि विवेचितं वर्तते। अतः तद्विषये अधिकम् अत्र न प्रतिपाद्यते। श्रूयमाणाः ये भवन्ति ध्वनयः तेषु ध्वनिषु यः अन्तिमः ध्वनिः भवति तस्य ध्वनेः यः अनुभवः भवति। एवं च पूर्वेषां ध्वनीनां नाशात् ध्वनीनां स्थितिस्तु न भवति, किन्तु पूर्वेषां ध्वनीनाम् अनुभवेन जन्यः आत्मनि संस्कारः भवति। तेनैव संस्कारेण सहितः अन्त्यवर्णस्य यः अनुभवः तेन पूर्णरूपेण यत् स्वरूपं ग्राह्यं भवति तत् स्फोटस्वरूपं यत् वर्तते तदेव स्फोटस्वरूपं स्फोटात्मकः शब्दः
दित्थादि पदानां तत्र वाच्यत्वेन कल्प्यते। दित्थ इति पदस्य वाच्यः अर्थः वर्तते व्यक्तौ कल्पितः, तत्तद् व्यक्तौ कल्पितः दित्थ इति संज्ञारूपः शब्दः। एष संज्ञारूपः शब्दः यद्यपि आकाशवृत्तिः तथापि संकेतसम्बन्धेन तस्यां व्यक्तौ व्यक्तिरूपे पदार्थे तिष्ठति। अतः संकेतसम्बन्धेन डित्थस्फोटवत्वं संज्ञिने अर्थात व्यक्तिविशेषे भवति। इत्थं डित्थादि शब्दानां अन्त्यया बुद्ध्या निःशेषेण ग्राह्यं बोध्यं संहृतक्रमं क्रमरहितं स्वरूपं यत् वर्तते स्फोटरूपं तदेव वक्त्रा यदृच्छया स्वेच्छया दित्थादिषु अर्थेषु उपाधित्वेन उपाधिरूपेण संज्ञारूपोपाधिरूपेण सन्निवेश्यते इति सः अयं सन्निवेशितः संज्ञारूपः यः धर्मः वर्तते स एव यदृच्छात्मकः उच्यते। इत्थं शब्दानां चतुर्षु एषु उपाधिषु संकेतः भवति। संकेतिताः एते एव भवन्ति संकेतग्रहस्य विषयाः। एते एव चत्वारः उपाधयः भवन्ति। अत्र प्रमाणं वर्तते। महाभाष्यकारः मम्मटः समुद्धरति गौ शुक्लश्चलो डित्थ इत्यादौ चतुष्टयी शब्दानां प्रवृत्तिः इति भाष्यकारः। प्रवृत्तिः इत्यनेन प्रवृत्तिनिमित्तं ग्राह्यं नामैकदेशग्रहणे नामग्रहणम् इति भवति। यथा भीमसेनः इति कथनेन भीमसेनः नाम वर्तते, भीम इति कथनेन सेन इति कथनेन तस्यैव बोधः भवति। तत् शब्दानां प्रवृत्तिनिमित्तं यद् भवति प्रवृत्तिः सा चतुष्टयी भवति, प्रकारचतुष्टयवती भवति। तो गौः शुक्लः चलो डित्थः। तो गौः इत्यत्र प्रवृत्तिनिमित्तं वर्तते गोत्वं, शुक्लः गौः इति शब्दस्य प्रवृत्तिनिमित्तं वर्तते गोत्वं, शुक्लशब्दस्य प्रवृत्तिनिमित्तं वर्तते शुक्लगुणः, चल इति शब्दस्य प्रवृत्तिनिमित्तं वर्तते चलनक्रिया, एवं च डित्थ इति पदस्य संकेतितः अर्थः अथवा प्रवृत्तिनिमित्तं वर्तते डित्थ इति क्रमरहितः स्फुटात्मकः वक्त्रा व्यक्तिविशेषे कल्पितः संज्ञारूपः शब्दः एव डित्थ शब्दस्य प्रवृत्तिनिमित्तम् अस्ति। एवं इति महाभाष्यकारः महाभाष्यकारस्य मतम् आश्रित्य अत्र मम्मटेन संकेतितश्चतुर्भेदः इति प्रतिपादितम्। अयमेव पक्षः प्रायेण सर्वेषाम् अलङ्कारिकाणां वर्तते। अतएव विरोधालङ्कारस्य निरूपणं यदा दशमे उल्लासे अयं करोति तदा जातेः जात्यादिभिः गुणस्य एवं गुणादिभिः विरोधं स दर्शयति। विरोधालङ्कारस्य विभागं च मम्मटः करोति। स विभागः एतत् सिद्धान्तानुसारेणैव सम्भवति। अतः संकेतितश्चतुर्भेदः इति कारिकायाः यः अंशः स व्याख्यातः।